हरये नमः। श्रीगुरुचरणकमलेभ्यो नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः, श्लोक 47। सञ्जय उवाच, एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत्, विसृज्य सशरं चापं शोकसंविग्नमानसः। एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत्, विसृज्य सशरं चापं शोकसंविग्नमानसः। अर्थ, संजय बोले, रणभूमि में शोक से उद्विग्न मन वाले अर्जुन इस प्रकार कहकर बाण सहित धनुष को त्याग कर रथ के पिछले भाग में बैठ गए। ॐ तत्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः।